ஸ்ரீபாதுகாசகஸ்ரம் அபிஷேக பத்ததி தொடர்கிறது. ஸ்ரீமான் வேங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவரியோ மே சந்நிதத்தாம் சதா ஹ்ருதி. பாதபாத் உபஹ்ருதா पादपादुपहृता रघूत्वहात् रघूत्वहात् आलवालमिव पीठम् आलवालमिव पीठम् आश्रिता अभ्यसेचि भवति तपोधनैः पारिजातलतिकेव पादुके अलघुभिरभिषेक व्यापृतैः अम्बुभिस्ते दिनकरकुलदैन्यं पादुके क्षालयिष्यन् सकलु कमलयोनेः सूनुराधत्तमन्त्रेषु अधिकनियमयोगां शक्तिमाथर्वणेषु दिनकरकुलजानां देवी पृथ्वीपतीनां निरुपधिमधिकारं प्राप्नुवत्यां भवत्याम् अजनिषत समस्ताः पादुके तावकीन स्नपनसलिलयोगान् निम्नगास्तुङ्गभद्राः तव विधिवदुपात्ते सार्वभौमाभिषेके भरतसमयविद्भिः पादुके मन्त्रिमुख्यैः त्वतवति निजकर्म स्थायिनीनां प्रजानां प्रथमयुगविशेषाः प्रादुरासन् विचित्राः अवसितरिपुशब्दान् अन्वभूत्वम्
अन्वभूस्त्वं तदानीम् अन्वभूस्त्वं तदानीम् अन्वभूस्त्वं तदानीं रघुपतिपदरक्षे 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 लब्धराज्याभिषेक लब्धराज्याभिषेका लब्धराज्याभिषेका सलितभुजलतानां चलितभुजलतानां चलितभुजलतानां चामरग्राहिणीनां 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 मणिवलयनिधानैः मणिवलयनिधानैः मणिवलयनिनादैः मेधुरान् मन्त्रघोषान् मेदुरान् मन्त्रघोषान् मेदुरान् मन्त्रघोषान् समुचितमभिषेकम् समुचितमभिषेकं समुचितमभिषेकं पादुके प्राप्नुवत्याम् पादुके प्राप्नुवत्यां पादुके प्राप्नुवत्यां त्वयि विनिपतितानां त्वयि विनिपतितानां त्वयि विनिपतितानां देवि तीर्थोदकानां देवि तीर्थोदकानां देवि तीर्थोदकानां ध्वनिरनुगतमन्त्रः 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 शीधतां कोसलानां सीदतां कोसलानां सीदतां कोसलानां समयितुमलमासीत् शमयितुमलमासीत् समयितुमलमासीत् शङ्कुलान् आर्तनादान् सङ्कुलान् आर्तनादान् सङ्कुलान् आर्तनादान् दिविषदनुविधेयम् दिविषदनुविधेयं दिविषदनुविधेयं देवि राज्याभिषेकम् देवि राज्याभिषेकं देवि राज्याभिषेकं भरत इव यदि त्वम् भरत इव यदि त्वं भरत इव यदि त्वं पादुके नान्वमं स्थाः पादुके नान्वमं स्थाः पादुके नान्वमं स्थाः कथमिव रघुवीरः कथमिव रघुवीरः कथमिव रघुवीरः कल्पयेत् अल्पयत्नः कल्पयेत् अल्पयत्नः कल्पयेत् अल्पयत्नः त्रिचतुरशरपातैः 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 तादृशं देवकार्यम् तादृशं देवकार्यं तादृशं देवकार्यं कतिचन पदपद्म कतिचन पदपद्म कतिचन पदपद्म स्पर्शसौख्यं त्यजन्ति स्पर्शसौख्यं त्यजन्ति स्पर्शसौख्यं त्यजन्ति व्रतमथुलमथास्त्वं व्रतमतुलमधास्त्वं व्रतमतुलमधास्त्वं वत्सरान् सावधाना वत्सरान् सावधाना वत्सरान् सावधाना रघुपतिपदरक्षे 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 राक्षसैस्त्रासितानां राक्षसैर्त्रासितानां राक्षसैर्त्रासितानां रणरणकविमुक्तं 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 येन राज्यं सुराणां येन राज्यं सुराणां येन राज्यं सुराणाम् अथर्वोपज्ञं ते विधिवत् अथर्वोपज्ञं ते विधिवत् अथर्वोपज्ञं ते विधिवत् अभिषेकं विदधताम् अभिषेकं विदधताम्
अभिषेकं विदधताम् वसिष्ठादीनामपि वसिष्ठादीनामपि उपचितचमत्कारपरया उपचितचमत्कारभरया त्वदास्तान्या त्वदास्थान्या रङ्गक्षितिरमण पादावनितदा रङ्गक्षितिरमणपादावनित्वदा लघीयस्योजाता रघुपरिषताहो पुरुषिकाः रघुपरिषदाहो पुरुषिकाः अभिषेचयतु स रामः अभिषेचयतु स रामः पदेन वा स्पृशतु पादुके भवतीम् पदेन वा स्पृशतु पादुके भवतीम् अविशेषित महिमा त्वम् क्व वा विशेषः क्व वा विशेषः क्षमा समेतानाम् अभिषेक पद्धतिः मुच्चिट्टु कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।